ओम श्री गणेशा शारदा गुरुभ्यो नमो नमः। ओम श्री गुरुवायूरप्पा शरणम्। दशकं 94 तत्वज्ञानोत्पत्ति। शुद्धा निष्कामधर्मैः प्रवरगुरुगिरातल स्वरूपं परं ते। शुद्धं देहेन्द्रियादि व्यपगतमहिरा व्याप्तमावेदयन्ते। नानात्वस्थौल्यकार्श्यादिदुगुणजवपुः सङ्गतोऽध्यासितं ते। वह्नेर्दारुप्रभेदेषु इव महदनुदा दीप्तता सन्ततादि। आशाराख्या अधरस्तारिणी समनुमिलशिष्यरूपोत्तरारा। ज्ञावेदोद्भासितेन स्फुटतरिपरिबोधाग्निना दह्यमाने। कर्माली वासना तत्कृतदनुभुवना भ्रान्तिकान्तारपूरे। दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी खल्वस्था। एवं तत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेशहानिरुपायः। नैकान्तात्यन्तिकास्ते कृषिवदगदा षाड्गुण्यषट्कर्मयोगाः। दुर्वैकल्यैरकल्या अभिनिगमपदाः तत्पराण्यव्यवाप्ताः। मत्तास्त्वां विस्मरन्तः प्रसजति पदने यान्त्यनन्तान् विषादान्। त्वल्लोकादन्यलोकः कुनुभयरहितो यत्परार्थद्वयान्ते। त्वद्वीरः सत्यलोकेऽपि न सुखवसति पद्मभू पद्मनाभा। एवं भावे तधर्मार्जितबहुतमसां काकथानारकाणां तन्मे त्वं चिन्तिबन्धं वरदा कृपणबन्धो कृपापूरसिन्धो। याथात्यात्तन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षो मायाविद्यातनुभ्याम् तव तु विरचितो स्वप्नबोधोपमोदो। बद्धे जीवद्विमुक्तिं गतवती च पिता तावती तावदेको। भुङ्क्ते देहद्रुमस्थो विषयफलरसन् नापुरो निर्व्यथात्मा। जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे। तन्नामाशुद्धबुद्धेः न च लघुमनसः शोधनं भक्तितोऽन्यथा। तन्मे विष्णो कृषीष्टाः तुयि कृतसकलप्रार्पणं भक्तिभारं। येन स्याम् अंशु किञ्चित् गुरुवचनमिळत् त्वत्प्रबोधस्त्वदात्मा। शब्दब्रह्मण्यभिहा प्रियतितमनसः त्वां न जानन्ति केचित्। कष्टं वन्ध्यश्रमास्ते चिरतरमिहगाम् बिभ्रदे निष्प्रसूतिं। यस्यां विश्वाभिरामाः सकलमलहराः दिव्यलीलावताराः। सच्चिल्सान्द्रं च रूपं तव निगदितं तां न वाचं प्रियासं। यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भुवन्। एवं चानन् अन्यभावः तनुभजनमे वाद्रिये चैद्यवायिरिन्। त्वल्लिङ्गानां त्वदङ्घ्री प्रियजनसदसां दर्शनस्पर्शनादिः। भूयान्मे त्वत्प्रभुजानदिनुरिगुणा कर्मानुवृत्त्यादरोभिः। यद्यल्लभ्येत तत्तत्तव समुपहृतं देवसासोऽस्मितेऽहम्। त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव। सूर्याग्निब्राह्मणात्मादिषु रचितचतुर्बाहुमाराधये त्वाम्। त्वत्प्रेमाद्वत्तरूपो मम सततमपि शण्डदां भक्तियोगः। ऐक्यं दे दानहोम व्रतनियमतपःसाङ्ख्ययोगे दुरापम्। तुत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम्।
भक्तेशन्येषु भूयस्वपि बहुमनुषी भक्तिमेव त्वमासां तन्मे तुल्भक्तिमेव दृढयः हरगदान् कृष्णपादालेशा। ओं श्री गुरुवायूरप्पा शरणं श्रीकृष्णपरब्रह्मणे नमो नमः।